कलयति कलुषं मातृकुक्षौ स्थितम् मा विन्मूत्रा मेध्यमध्ये कथयति नितरां जाठरो जातवेदाः यद्यद्वै तत्र दुःखं यथयति नितरां शक्यते केन वक्तुं क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेवशम्भो बाल्ये दुःखातिरेकान्मललुलितवपुः स्तन्यपाने पिपासु नो शक्यश्चेन्द्रियभ्यो भवगुणजनिताः यन्तवो मां तुदन्ति नानारोगातिदुःखा द्रुतितपरवशः शङ्करं न स्मरामि प्रौढोहं यौवनस्तु विषयविषधरैः पञ्चभिर्मसन्दौ दष्टौ नष्टो विवेकः सुतधनयुवतिस्वादुसौख्ये निषण्णः शिवै चिन्ताविहीनं मम हृदयमहो मानगर्वाधिरूढम् क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेवशम्भो वार्धक्ये चेन्द्रियाणां विकलगतिमतश्चादिदैवातितापैः प्राप्तैरोगैर्वियोगैर्वचनकृशशतनोर्ज्ञप्तिहीनं च दीनम् मिथ्यामोहाभिलषैर्भमति मम मनो दुर्जटेर्ध्यानशून्यं क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शम्भो स्नात्वा प्रत्यूषकाले स्वपनविधिविधौ नाकृतं गाङ्गतोऽयं पूजार्थं वा कदाचिद् बहुतरगहने खण्डबिल्विदलं वा नानीता पद्ममाला सरसि विकसिता गन्धपुष्पैस्त्वदर्धं क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शिम्भो दुग्धैर्मद्वाज्ययुक्तै ధది గుళ సహితయి స్నాపితం నైవలింగం నోలిప్తం చందనాధ్యి కనక విరచితయి పూజితం నప్రసునై దూపయి కర్పూరది పైర్ వివిధరసయుతయి నైవభ� शिव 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 भोः श्रीमहादेव शिम्भो नो शक्यं स्मार्तकर्मप्रतिपदगहने पृच्छ वायाकुलाढ्ये श्रौते वार्ता कथं मे विजकुलविहते ब्रह्ममार्गानुसारे। तत्त्वज्ञाते विचारे श्रवणमननयोः किं निधि क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शंभो ध्यात्वा चित्ते शिवाख्यां प्रचुरतरधनं नैव दत्तं द्विजेभ्यो हव्यन्ते लक्षसन्त्यैर्हुतवहवदनेनार्पितं बीजमन्त्रैः नो तप्तं गङ्गातीरे व्रतजपनियमैः रुद्रजाप्यं न जप्यं क्षन्तव्यो मे पराधः शिव शिव श्रीमहादेव शिंभू नग्नो निसङ्गशुद्धस्त्रिगुणविरहितो ध्वस्तमोहान्धकारो न्यासाग्रे नस्तद्दृष्टिर्विदितभवगुणो नैव दृष्टः कदाचित् उन्मन्यावस्तया विगतगतिमतिः शङ्करं न स्मरामि क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शम्भो स्थित्वा स्थाने सरोजे प्रणवमयमरुत्कुम्भिते सूक्ष्ममार्गे शान्ते स्वान्ते प्रलीने प्रकटितविभवे दिव्यरूपे शिवाख्ये लिङ्गाग्रे ब्रह्मवाक्ये सकलतनुगतं शङ्करं न स्मरामि क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शम्भो हृद्यं वेदान्तवेद्यं हृदयसरसिजे दीप्तमुद्यत्प्रकाशं सत्यं शान्तं स्वरूपं सकलमुनिमनः पद्मषण्डैकवेद्यं जागृत्स्वप्ने सुषुप्तौ त्रिगुणविरहितं शङ्करं न स्मरामि क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शिंभो చంద్రోద్భాసి శేఖరీ స్మరహరి గంగాధరి శంకరీ సర్పైర్భూషితంఠకర్ణవిమరే నేత్రోత్ వైశ్వానరీ దంతివక్తృతరాంబరహరి త్రైలక్యసారీ హరీ मोक्षार्धं कुरु चित्तवृत्तिमममला मन्येस्तु किं कर्मभिः किं यानेन धनेन बाजिकरिभिः प्राप्तेन राज्ञेन किं किं वा पुत्रकलत्रमित्रपशुभिर्देहेन गेहेन किम् ज्ञात्वयि तत्क्षणभङ्गुरं सपदिरेत्याज्यं मनो दूरतः स्वात्मार्धं गुरुवाक्यतो मनश्रीपार्वतीवल्लभम् पौरहित्यं व्रजनिचरितं ग्रामणीत्वं नियो मठापत्यं हृण्यतवचनं साक्षिवादः परान्नं ब्रह्म द्वेषः कलजनरतिः प्राणिनां निर्धयत्वं मा भूदेवं मम पशुपते जन्मजन्मान्तरेषु आयुर्ण्यश्यति पश्यतां प्रतिदिनं याति यातिक्षयं यौवनं प्रत्ययान्ति गताः पुनर्नदिवसाः कालो जगद्भक्षकः <thoughtful> लक्ष्मीस्तोयतरङ्गभङ्गचपला विद्युज्जलं जीवितं तस्मान् मां शरणागतं करुणया त्वां रक्षरक्षाधुना आदौ कर्मप्रसङ्गात् कलयति कलुषं मातृकुक्षौ स्थितम् मा विण्मूत्रा मेध्यमध्ये कथयति नितराम जाठरो जातवेदाः यद्यद्वै तत्र दुःखं यथयति नितराम् शक्यते केन वक्तुं क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेवशम्भो बाल्ये स्तन्यपाने पिपासु नो शक्यश्चेन्द्रियभ्यो भवगुणजनिताः जन्तवो मां तुदन्ति नानारोगातिदुःखा द्रुतितपरवशः शङ्करं न स्मरामि प्रौढोहं यौवनस्तु विषयविषधरैः पञ्चभिर्मर्मसन्दौ दष्टौ नष्टो विवेकः सौखे निषण्णः शिवै चिन्ताविहीनं मम हृदयमहोमानगर्वाधिरूढं क्षन्तव्यो मे पराधः शिव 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 भोः वार्धक्ये चेन्द्रियाणाम् विकलगतिमतश्चादिदैवातितापैः प्राप्तैरोगैर्वियोगैर्वशनकृशशतनोर्ज्ञप्तिहीनं च दीनं मिथ्यामोहाभिलषैर्भ्रमति मम मनो दुर्जटेर्जानशून्यम् क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शिम्भो स्नात्वा प्रत्यूषकाले स्वपनविधिविधौ नाकृतं गाङ्गतोऽयं पूजार्थं वा कदाचिद्बहुतरगहने खण्डबिल्विदलं वा नानीता पद्ममाला सरसि विकसिता गन्धपुष्पैस्त्वदर्धं क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शम्भो स्नापितं नैव लिङ्गं नो लिप्तं चन्दनाद्यैः కనక విరచ పూజిత ప్రసూనై ధూపై కర్పూరదీపైర్వివిధరసైర్నై భక్షోపహారైంతవ్యో మే పరాధ శివ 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 భో శ్రీమహేవంభో नो शक्यं स्मार्तकर्मप्रतिपदगहने पृच्छवायाकुलार्घ्ये श्रौते वार्ता कथं मे विजकुलविहते ब्रह्ममार्गानुसारि तत्त्वज्ञाते विचारे श्रवणमननयोः किं निधि क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शम्भो जात्वा चित्ते शिवाख्यां प्रचुरतरथनं नैव दत्तं द्विजेभ्यो हव्यन्ते लक्षसङ्ख्यैर्हुतवहवदने नार्पितं बीजमन्त्रैः नो तप्तं गङ्गातीरे व्रतजपनीयमैः रुद्रजाप्यं न जप्यं क्षन्तव्यो मे पराधः शिव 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 भूः श्रीमहादेव शिंभो नग्नो निसङ्गशुद्धस्त्रिगुणविरहितो ध्वस्तमोहान्धकारो न्यासाग्रे नस्तद्दृष्टिर्विदित भव गुणो नैव दृष्टः कदाचित् उन्मन्यावस्थया त्वां विगतगतिमतिः शङ्करं न स्मरामि क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शम्भो स्थित्वा स्थाने सरोजे प्रणवमयमरुत्कुम्भिते सूक्ष्ममार्गे शान्ते स्वान्ते प्रलीने प्रकटितविभवे दिव्यरूपे शिवाख्ये लिङ्गाग्रे ब्रह्मवाक्ये सकलतनुगतं शङ्करं न स्मरामि क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शिंभो हृद्यं वेदान्तवेद्यं हृदयसरसिजे दीप्तमुद्यत्प्रकाशं सत्यं शान्तं स्वरूपं सकलमुनिमनः पद्मषण्डैकवेद्यं जागृत्स्वप्ने सुषुप्तौ విరహితం శంకరం నస్మరామి క్షంతవ్యో మే పరాధ శివ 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 భోమహే శంభో చంద్రోద్భాసి స్మరహరే గంగాధరే గంగాధరీ శంకరీ వివరే नेत्रोत्थ वैश्वानरे दन्तित्वकृतसुन्दराम्बरधरे त्रैलोक्यसारी हरे मोक्षार्धं कुरु चित्तवृत्तिमममला मन्येस्तु किं कर्मभिः किं यानेन धनेन वाजिकरिभिः प्राप्तेन राज्ञेन किम् किं वा पुत्रकलत्रमित्रपशुभिर्देहेन गेहेन किं ज्ञात्वयितक्षणभङ्गुरं सपदिरेत्याज्यं मनो दूरतः स्वात्मार्धं गुरुवाक्यतो भजमनश्रीपार्वतीवल्लभम् पौरहित्यं व्रजनिचरितं ग्रामनीत्वं नियोग मठापत्यं हृण्यतवचनं साक्षिवादः परानं। ब्रह्म द्वेषः कलजनरतिः प्राणिनां माभूदेवं मा भूदेवं मम पशुपते जन्मजन्मान्तरेषु आयुर्णश्यति पश्यतां प्रतिदिनं यातिक्षयं यौवनं प्रत्ययान्ति गताः पुनर्नदिवसाः कालो जगद्भक्षकः लक्ष्मीस्तोयतरङ्गभङ्गचपला विद्युज्जलं जीवितं तस्मान् मां शरणागतम् करुणया त्वां रक्ष रक्षाधुना इति श्रीशिवापराधक्षमापणास्तोत्रम् सम्पूर्णम्